क्रदुण्डमहाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभि ते सदा वन्दिता सा भगवती निशेषजाड्यामः गुरुरब्रह्मा गुरुरविष्णुः गुरुर्देवो गुरु महेश्वरः गुरुःसाक्षात् परब्रह्म तस्मै नमः ी मरं तुण्डलीताय पातु मित्र समागत्य तिष्ठमानन्दकन्दं परब्रह्मलिन्द प्रतीपाण्डरं युक्तः प्रविश्य मम वाचमि मां प्रसुता सञ्जीवय शक्तिधर स्वधाना अन्यांशहस्तचरणश्रवणत्वकादि प्राणा नमो भगवते पुरुषाय तुभ्यं जाची पुण्यकथा उदारचरिता गाता योगी मुनि प्रेमण पुण्यवन्त हरिजना तल्लीनहोति मरी तो श्री तिरुमलवासनित्यकरितो गोविन्दनामे हरि तु पण्ढरि सदारमतसे विठल गोपालकृष्णभग